येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। क्रतुत्थादि सूत्रान्तात् ठक् इति सूत्रम् अस्माभिः आरब्धम्। क्रतु उत्थादि सूत्रान्तात् तत्र विषयत्रयम् उक्तम्। क्रतुवाचकशब्दाः यज्ञविशेषाः, अनन्तरं पुनः किमुक्तं विशेषवाचकशब्दः इति उक्तं। तत्र क्रतुविशेषवाचकः क्रतुविशेषवाचिनामेव इह ग्रहणम्। तेभ्यः मुख्यार्थेभ्यः वेतितरि तत्प्रतिपादिकग्रन्थपरेभ्यस्तु अध्येतरि इति विषयद्वयमस्ति। अर्थात् क्रतुविशेषः यदाग्निष्टोम वा भवतु, वाचपेय वा भवतु, अग्निहोत्रं वा किमपि यत्किमपि तत्र अस्ति तत्सर्वं तत्र विशेष क्रतुविशेषः इति। तेभ्यः मुख्यार्थेभ्यः वेदितरि, अर्थात् तं ये क्रतुविशेषमुख्यार्थः ततः वेदितरि। वेदितरि इत्युक्ते यः जानाति तस्य तस्मिन् अर्थे तत्प्रतिपादिकग्रन्थपरेभ्यः इदानीम् अग्निष्टोम प्रतिपादक कश्चन ग्रन्थः इति अस्ति चेत् तस्य अध्येतरि, स यः पठति तदधीते इत्यर्थे। तस्य ग्रन्थस्य अध्ययनं यः करोति अनन्तरम् अन्यथा तद् विषयं यः जानाति, एतयोः द्वयोः मध्ये अर्थात् वेत्ता अध्येता च एतस्मिन् अर्थे क्रतु इति विषयः। पुनः उक्तादिगणपठितशब्देभ्यः पुनः यस्य शब्दस्य अन्ते सूत्रशब्दम् अस्ति सूत्रान्तात् ठक् भवति इति उक्तम्। तर्हि एवम् एतेषां शब्दानां तत्र प्रयोगः भवति इति। तत्र अग्निष्टोमिकः वाचपेयिकः इति उक्तं द्वयं। तत्र क्रतुविशेषवाचिनाम् उदाहरणं तत्र अग्निष्टोमिकः वाचपेयिकः इति। उक्तं सामविशेषः इति। उक्तं नाम सामविशेषः तल्लक्षणपरः ग्रन्थविशेषणः लक्षणया उक्तम् इति। तत्र लक्षणया किमस्ति? तल्लक्षणपरः सामविशेषलक्षणपरः ग्रन्थविशेषः लक्षणया तस्य नाम ग्रन्थस्य नाम किमस्ति? उक्तम् इति लक्ष्यार्थं तत्र स्वीकरणीयम्। तदधीते वेद वा औक्तिकः इतावत्पर्यन्तं मया ह्यः प्रतिपादितं। तदधीते इति उक्तग्रन्थं यः वेद अथवा यः अधीते, उक्तम् अधीते वेद वा औक्तिकः इति तत्र अस्ति इति एतावत्पर्यन्तं मया ह्यः प्रतिपादितं। तदनन्तरं तत्र मुख्यार्थात् उक्तशब्दात् ठगणौ न इष्येते इत्यपि अस्ति। अर्थात् अत्र तु लक्ष्यार्थमस्ति। अत्र लक्ष्यार्थमस्ति। तल्लक्षणपरः ग्रन्थविशेषः लक्षणया उक्तम् इति उक्तम् अर्थात् लक्ष्यार्थमस्ति। अत्र लक्ष्यार्थं स्वीकृतम् इत्युक्ते लक्ष्यार्थं नाम गौणमस्ति, मुख्यार्थः नास्ति। यत्र मुख्यार्थात् उक्तशब्दस्य मुख्यार्थात् अथवा मुख्यार्थात् उक्तशब्दात् ठगणौ न इष्यते इति एकं वाक्यमपि अस्ति तत्र। तदपि उक्त्वा, अर्थात् यत्र मुख्यार्थः भवति तत्र ठक् प्रत्ययः वा अण् प्रत्ययः वा न भवति इत्यपि तत्र उक्तं। मुख्यार्थः उक्तशब्दात् ठक् अथवा अण् प्रत्ययः न स्यात् इति उक्तं तत्र। न स्यात् इति उक्तम्। उक्तादिगणपठितशब्देभ्यः
तत्र अग्रिम उदाहरणानि उक्तादिगणे पठित अन्येषां शब्दानां तत्र विवरणं क्रियते। तत्र एकः शब्दः अस्ति न्यायम् अधीते वेद इत्यर्थे नैयायिकः इति प्रयोगः। न्यायम् इति अस्ति शब्दः, उक्तादिगणे अयं शब्दः अस्ति। तर्हि न्यायशब्दात् नैयायिकः इति रूपं भवति। नैयायिकः इति रूपं भवति। कथं तत्र भवति इति वयं पश्यामः। तत्र अस्ति उक्तादिगणपठितशब्दः। तत्र न्यायशास्त्रम् अधीते अथवा न्यायशास्त्रं वेद इत्यर्थे न्यायशब्दात् अनेन सूत्रेण ठक् प्रत्ययः भवति। न्यायशास्त्रात् अनेन न्यायशब्दात् ठक् प्रत्ययः भवति। न्याय ठक् ककारः इत् भवति। ककारः इत् भवति। तर्हि न्याय ठस्य इकः इति इकादेशः भवति। तर्हि न्याय इक इति भवति। तत्र वस्तुतः किति च इति आदिवृद्धि भवितुमर्हति। तं बाधित्वा तत्पूर्वम् अस्माभिः समासप्रकरणस्य तत् सूत्रं ह्यः अपि मया उक्तं। नैवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्यामैच् इति सूत्रं। किं सूत्रं? नैवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् ऐच्छागमः भवति। अत्र ऐच्छागमः भवति। तर्हि न्यायशब्दस्य यकारात् पूर्वं तत्र ऐकारः भवति। ऐच्छागमः ऐकारः भवति। तर्हि न ऐ या न ऐ य पुनः आय अस्ति। न्याय इत्यस्य आय। तर्हि कथं भवति? नकारः न ऐ य आय आय इक। किं भवति? नैयाय इक इति भवति। नैयाय इक। यस्येति च इति अकारलोपः। यस्येति च इति अकारलोपः। तर्हि नैयाय इक नैयायिक इति शब्दः भवति। न्यायशब्दस्य मध्ये ऐकारः आगच्छति। न प्लस् य न्याय न प्लस् य तन्मध्ये ऐकारः भवति। ऐकार आगमः भवति। न ऐ य आय इक। तो नैयायिक इति शब्दः भवति। नैयायिक नैयायिक शब्दः एवं निष्पद्यते। अग्रिमः शब्दः कः? वार्तिकः इति शब्दः। वार्तिकः वार्तिकः इत्युक्ते कः अर्थः? यः वृत्तिम् अधीते अथवा वृत्तिं वेद इत्यर्थे वार्तिकः इति शब्दः। अस्माकं वार्तिकम् इति तद् नास्ति। अत्र वार्तिकः इति भिन्नार्थे अस्ति। यः वृत्तिं जानाति, वृत्तिग्रन्थम् अध्येत अथवा वृत्तिग्रन्थं वेद इत्यर्थे वृत्तिशब्दात् किं भवति? वृत्तिशब्दात् ठक् प्रत्ययः भवति अनेन सूत्रेण। अर्थात् तत्र किमस्ति? वृत्तिग्रन्थम् अधीते वेद व इत्यर्थे वृत्ति इति शब्दात् ठक् प्रत्ययः भवति। ठक् प्रत्ययः भवति। ठक् प्रत्ययः भवति। तर्हि
वृत्ति इति शब्दात् ठक् प्रत्ययः ककारः इत् ठकारस्य स्थाने इक आदेशः वृत्ति इक वृत्ति इक वृत्ति इक वृत्ति इक इति स्थिते पुनः आदिवृद्धि वृ इति भवस्य आदिवृद्धि भवति चेत् आर् इति भवति उरण्ड्रपरः तर्हि वार्त् वार्ति इक वार्ति इक अनन्तरं किं भवति यस्येति च इति इकारलोपः वार्त् इक वार्तिक वार्तिक इति शब्दः भवति वार्तिकः इति सुप्रत्ययरुत्वे विसर्गे वार्तिकः इति शब्दः भवति पुनः लौकायतिकः इति शब्दः लौकायतिकः लोकायतं लोकायतं नाम भूतवादः लोकायतं नाम सामान्यतः चार्वाकसिद्धान्तं भवति खलु चार्वाकाणां सिद्धान्तमस्ति भूतवादः भौतिकवादिनः न तु आध्यात्मिकवादिनः भौतिकवादिनः लोकायताः इति वदन्ति लोकायतिकः उच्छेदवादः इति वदति तत् उच्छेदवादः तर्हि लोकायतम् अधीते लोकायतम् अधीते वेद वा इत्यर्थे लोकायत शब्दात् ठक् प्रत्ययः इक आदेशः लोकायत इक आदिवृद्धि लौकायत इक यस्येति च इति इक अकारलोपः लौकायत इक लौकायतिक लौकायतिकः इत्यादि एवं लौकायतिक इत्यादि इति उक्तं तत्र लौकायतिक इत्यादि अनन्तरम् एकं वार्तिकं सूत्रान्तात् तु अकल्पादेरेव इष्यते इति किमस्ति सूत्रान्तात् अकल्पान्तात् सूत्रान्त शब्दः भवति अत्र पूर्वं सूत्रे उक्तं खलु अत्र क्रतु उक्तादि सूत्रान्तात् इति अस्ति अत्र सूत्रान्त शब्दः क्रतु उक्तादि सूत्रान्तात् ये शब्दाः सूत्रान्त शब्दाः भवन्ति ततः ठक् प्रत्ययः भवति इति उक्तं यदा शुल्बसूत्रं कल्पसूत्रम् अथवा धर्मसूत्रम् इत्यादि सूत्रान्त शब्दाः तर्हि अत्र सूत्रान्त शब्दे कल्प त्यक्त्वा सूत्रान्तात् तु अकल्पादेरेव इष्यते इति कल्प छोड़कर कल्प सूत्रं त्यक्त्वा अन्येभ्यः सूत्रान्त शब्देभ्यः एव ठगिष्यते इति वार्तिकस्य अर्थः किमस्ति पुनरेकवारं पश्यतु सूत्रान्तात् कल्पसूत्रं त्यक्त्वा
कल्पसूत्रांत शब्दं त्यक्त्वा अर्थात कल्पसूत्रस्य शब्दात् किं न भवति कल्पसूत्रं त्यक्त्वा करणीयं भवति कल्पसूत्रस्य प्रयोगे कल्पसूत्रशब्दात् ठक् न भवति इत्यर्थः एक विशिष्टं व्याख्यानं तत्र दत्तं सांग्रहसूत्रिकः इति प्रयोगः सांग्रहसूत्रिकः यः संग्रहाख्यं सूत्रम् अधीते वेद संग्रहाख्यं ग्रन्थम् अधीते वेत्ति वा इत्यर्थः संग्रहो नाम व्याकरणग्रन्थः तत्र प्रसिद्धः अस्ति संग्रह नाम महाभाष्ये पस्पशान्निके संग्रहे एवं उक्तम् इत्यादि प्रयोगः पतञ्जलिना महागुरुणा उक्तमस्ति तत्र संग्रहग्रन्थे तु एवमस्ति इत्यादिकं तर्हि संग्रहग्रन्थः नाम प्रसिद्धः ग्रन्थः व्याकरणग्रन्थः पुनः नष्टम् अभवत् इत्युक्ते तद् इदानीम् उपलब्धं तथा नास्ति तर्हि संग्रह ग्रन्थं यः जानाति संग्रहग्रन्थे यानि सूत्राणि सन्ति तर्हि संग्रहाख्यं सूत्रम् अधीते वेत्ति इत्यर्थः तर्हि कथं भवति संग्रहशब्दः संग्रहसूत्रम् इति शब्दः संग्रहसूत्र प्रातिपदिकं तु संग्रहसूत्र इति भवति संग्रहसूत्र ठक् अन्य प्रक्रिया समान संग्रहसूत्र ठक् इकादेशः संग्रहसूत्र इक आदिवृद्धि सांग्रहसूत्र इक यस्य च इति अकारलोपः सांग्रहसूत्रिक सुप्रत्यय विसर्गे सांग्रहसूत्रिकः इति रूपं भवति सांग्रहसूत्रिकः इति अकल्पादेः किम् इति प्रश्नः अकल्पादेः इति किमर्थं सूत्रे वार्तिके उक्तम् अकल्पादेः इत्यस्य किं कारणं तथा तत्र तथा प्रयोग काल्पसूत्रिकः इति प्रयोगः नास्ति काल्पसूत्रिकः इति न भवति काल्पसूत्रः इति प्रयोगः अस्ति कथमस्ति काल्पसूत्रः अण्णन्त कल्पशब्दात् किं भवति अनन्तशब्दः भवति तत्र तदेव उक्तं काल्पसूत्रः इति काल्पसूत्रः इति अण् प्रत्ययान्तः शब्दः और इतोपि वार्तिकानि सन्ति तत्र बहूनि वार्तिकानि सन्ति एतस्मिन् सूत्रे विद्यालक्षणकल्पान्ता चेति वक्तव्यम् इति अस्ति विद्या लक्षण कल्प एतदन्तादपि उक्ते अर्थे ठक् इति कल्पशब्दस्य पुनः अत्र वार्तिककारः अन्यदानयति पश्यतु विद्या लक्षण कल्प कल्प अन्ते भवति चेत् साक्षात् कल्पशब्दात् न भवति पश्यतु अत्र काल्पसूत्रः इति अस्ति अण् प्रत्ययान्तः अस्ति परन्तु यदि कल्प अन्तशब्दः भवति अर्थात् अन्यस्य शब्दस्य अन्ते कल्पशब्दः भवति अत्र पश्यतु विद्या लक्षण कल्प एते शब्दाः यदि अन्ते भवन्ति तर्हि ततः ठक् वक्तव्यम् भवन्तः गच्छन्तु भवतां कुत्र मनोरमायां पश्यतु विद्या लक्षण कल्प एतदन्तादपि उक्ते अर्थे ठक् स्यात् ठक् इत्यर्थः के शब्दाः विद्या विद्या इति अन्ते भवति चेत् यदा त्रिविद्या इत्यादि प्रयोगः अस्ति लक्षण लक्षणशब्दः अस्ति
यत्र लक्षणशब्दः भवति तत्र तत्रापि पुनः तृतीयं किमस्ति कल्पशब्दः यदि अन्ते भवति चेत् एवम् एतदन्तात् किमस्ति विद्या लक्षण कल्पान्त कल्प एतदन्तादपि उक्ते अर्थे इत्युक्ते कः अर्थः तदधीते तद्वेद इत्यर्थे ठक् इत्यर्थः उक्ते अर्थे ठक् इत्यर्थः पुनः तत्रापि कश्चन नियमः इतोपि अस्ति अंकक्षत्रधर्म त्रिपूर्वाद् विद्यान्ताद् न इति वक्तव्यम् तदपि एकमस्ति तदग्रे पश्यामः एतस्य उदाहरणं प्रथमं कुर्मः तदनन्तरम् अग्रे अस्य उदाहरणमस्ति विद्यालक्षणकल्पान्तात् चेति वक्तव्यं वायसविद्दिकः इति वायसविद्दिकः तत्र किमस्ति वायसविद्यकः इत्युक्ते कः अर्थः तत्र काकविद्या अथवा पक्षिविद्या पक्षीणां विद्या पक्षीणां शास्त्रं जानाति यः तेषां विषये अधिकं जानाति इत्यादि अर्थे काकविद्या वायसशब्दः वायसः इत्युक्ते काकः वायसविद्या इत्युक्ते काकशास्त्रं तादृशमपि शास्त्रमस्ति भो काकशास्त्रमपि अस्ति पाकशास्त्रमिव काकशास्त्रमपि अस्ति तर्हि काकशास्त्रम् इत्युक्ते पक्षिविद्या इत्यर्थः काकविद्या वायसविद्या नाम काकविद्या वायसविद्यां वेद अधीते वा इत्यर्थे वायसविद्यां वेद अधीते इत्यर्थे ठक् प्रत्ययः अनेन वार्तिकेन विद्यालक्षणकल्पान्तात् चेति वक्तव्यम् इति वार्तिकेन ठक् प्रत्ययः भवति अन्य सर्वं समानं वायसविद्या ठक् वायसविद्यस्य इति चेत् अकारलोपः ठक् ठस्य इकः तर्हि सर्वम् अभवत् वायसविद्य इक वायसविद्दिक सुप्रत्यय ऋत्वे विसर्गे वायसविद्दिकः इति रूपं भवति वायसविद्दिकः इति रूपं भवति लक्षणशब्दस्य अस्ति गौलक्षणिकः इति यः गोलक्षणम् अधीते वेत्ति गोलक्षणम् अधीते वेद अधीते वा गोलक्षणं वेद अधीते वा इत्यर्थे गोलक्षणशब्दात् ठक् गोलक्षणशब्दात् ठक् तर्हि गोलक्षणशब्दात् ठक् भवति चेत् गौलक्षणिकः इति आदिवृद्धि अन्य सर्वं समानं गौलक्षण इका गौलक्षणिकः इति सिद्धरूपं समानम् अग्रिमम् उदाहरणमस्ति किम् अग्रिमम् उदाहरणं किमस्ति पश्यामः एवमेव आश्वलक्षणिकः इति अपरः शब्दः अश्वलक्षणं यः जानाति अश्वविद्या अश्वलक्षणं यः जानाति एवं तद् अश्वलक्षणशब्दः अश्वलक्षणठक् अश्वलक्षणायिक आदिवृद्धि आश्वलक्षणायिक अस्य च इति अकारलोपः आश्वलक्षणिकः इति कल्पान्तशब्दस्य उदाहरणमस्ति
कल्पान्तशब्दस्य उदाहरणमस्ति पाराशरकल्पिकः इति शब्दः। पाराशरकल्पिकः, पराशरकल्पम् अधीते वेति वेद वा, अर्थात यः कोऽपि वा पराशरकल्पं नाम शास्त्रं जानाति अथवा अध्ययनं करोति सः पाराशरकल्पिकः। सः पाराशरकल्पिकः। पराशरकल्पिकः इत्युक्ते स्पष्टं भवति। पराशरकल्प ठक् इकादेशः आदिवृद्धि पाराशरकल्प इक पाराशरकल्पिका इति भवति। अंग क्षत्र धर्म त्रिपूर्वाद् विद्यान्तात् न इति वक्तव्यम् इति। पूर्वसूत्रे विद्यान्त शब्दानां ठक् प्रत्ययः उक्तः, अर्थात् यस्य शब्दस्य अन्ते विद्या इति शब्दः अस्ति तस्मात् ठक् वक्तव्यम् इति उक्तम्। परन्तु तत्र द्वित्राणां शब्दानां व्यावृत्तिः अत्र भवति। यदा अंगविद्या, क्षत्रविद्या, धर्मविद्या, त्रिविद्या एतेषां चतुर्णां किं नास्ति, न इति वक्तव्यं, ठक् न इति वक्तव्यं। तत्र ठक् प्रत्ययः न भवति। कस्मात् कस्मात् शब्दात्? अंगविद्या, अंग क्षत्र धर्म त्रि एतेभ्यः त्रि पूर्वात् विद्यान्तात्, एतत् पूर्वात् विद्यान्तात्। मनोरमा पश्यतु। अंग क्षत्र धर्म त्रि एतत् पूर्वकात् विद्यान्तात् समासान्तात् ठक् न इत्यर्थः। ततश्च अणेव, ततश्च अणेव, तत्र अण् प्रत्ययः एव भवति, अण् प्रत्ययः एव भवति इत्यर्थः। अण् प्रत्ययः भवति। तत्र किं अस्ति? अंग क्षत्र धर्म त्रि एतत् पूर्वकात् विद्यान्तात् समासान्तात् ठक् न इत्यर्थः। तदस्य अणेव इति। तत्र उदाहरणानि कानि इति वयं पश्यामः। यदा प्रथममस्ति आङ्गविद्यः इति। आङ्गविद्यः पश्यतु, आङ्गविद्यः, क्षात्रविद्यः, धर्मविद्यः। अंगविद्यामधीते वेद वा, अंगविद्यां यः जानाति, अंगविद्यां यः पठति सः कः? सः वदति आङ्गविद्यः। आङ्गविद्यः अण् भवति। अंगविद्या अ आदिवृद्धि, आङ्गविद्या अ यस्य इति च इति आकारलोपः। आङ्गविद्य अण अ आङ्गविद्य सुप्रत्यय विसर्गे आङ्गविद्यः इति रूपं भवति। आङ्गविद्यः। एवमेवं क्षत्रविद्यां जानाति, क्षत्रविद्यामधीते वेद वा इत्यर्थे क्षात्रविद्यः। धर्मविद्याम् अधीते वेद इत्यर्थे धर्मविद्यः। समानरूपाणि, प्रक्रिया समाना, विशेषतया किमपि वक्तव्यं नास्ति। आदिवृद्धि अनन्तरं यस्य इति च इति अकारलोपः इति सर्वत्र समानम्। त्रिविधा विद्या त्रिविद्या, त्रिविधा विद्या त्रिविद्या, त्रिविधा विद्या त्रिविद्या इत्युक्ते त्रयाणां वेदानाम् अध्येता। त्रिवेदी इति वदति खलु, त्रिवेदी, त्रिवेदी, द्विवेदी, चतुर्वेदी इत्यादि प्रयोगाः भवन्ति। यः चतुरः वेदान् जानाति सः चतुर्वेदी, यः विद्यात्रयं जानाति सः त्रिवेदी, द्वयं जानाति सः द्विवेदी,
परन्तु एते वेदिनः किमपि न जानन्ति इति तु परमार्थः। केवलं केवलं नाम्ना द्विवेदी त्रिवेदी चतुर्वेदी इत्यादि केवलं नामधारिणः। यदा भिन्न भिन्न चतुर्वेदिनः सर्वत्र वयं शृणुमः, त्रिवेदिनः चतुर्वेदिनः द्विवेदे, ते किमपि न जानन्ति, किमपि एकं वेदमपि न जानाति, अर्थं वेदमपि न जानाति। परन्तु केवलं पुरातनकाले तथा एव नामकरणम् आसीत्, तदेव चतुर्वेदी इति वदति। तत्र भिन्नप्रदेशेषु चतोपाध्याय इत्यादिकं वदति, चतोपाध्याय इत्यादिकं वदति, तदपि उपाध्यायाः एतत् सर्वे जानन्ति। अस्तु, त्रिविधा विद्या त्रिविद्या ताम अधीते वेद व ताम अधीते वेद व इति त्रैविध्यः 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 त्रिविद्या इति शब्दः त्रिविद्या त्रिविद्यामधीते वेद इत्यर्थे त्रिविद्या इति शब्दात् ठक् प्रत्ययः भूत्वा तत्र किं भवति, ठक् इक आदेशः सर्वम् पूर्वोक्तं त्रिविद्या त्रैविद्या आदिवृद्धि त्रैविद्यः इति रूपं भवति। आख्यान आख्यायिके इतिहास पुराणेभ्यश्च तत्रापि एवं ठक् प्रत्ययः भवति। आख्यानमधीते आख्यायिका इतिहास पुराण एतेभ्यः अपि आख्यान आख्यायिका इतिहास पुराण एभ्यश्च उक्ते ठक् वक्तव्ये इत्यर्थः। उक्ते अर्थे उक्ते ठक् वक्तव्यः इत्यर्थः। तत्र तत्र किं भवति, तत्र आख्यान शब्देन आख्यायिका शब्देन च आख्यान विशेषवाचिनः आख्यायिका विशेषवाचिनश्च ग्रहणं, विशेषवाचिनः ग्रहणं, कमपि विशिष्टं आख्यानम् अथवा विशिष्टम् आख्यायिका इति अस्ति। इतिहास पुराण शब्दयोस्तु स्वरूपयोरेव इतिहासः इत्येव, इतिहासं पठति इति स्वरूपपरमस्ति। आख्यानं नाम किमस्ति, आख्यानं नाम कथाप्रबन्धः। आख्यानं संस्कृते आख्यानम् इत्युक्ते किमस्ति, कथाप्रबन्धः, कथा तदा आख्यानम्। आख्यायिकोपलब्धार्था पुराणं पञ्चलक्षणम् इत्यमरः। आख्यायिका उपलब्धार्था पुराणम् इति पञ्चलक्षणमिति तत्र इत्यमरः। आख्यायिका आख्यायिका अपि नोवेल् इति वदति खलु, तदेव आख्यायिका इति वदति। इतिहासः नाम पुरावृत्तम् इति, इतिहासं नाम पुरावृत्तम्। सर्गश्च प्रतिसर्गश्च वंशमन्वन्तराणि च वंशानुचरितं चेदि पुराणं पञ्चलक्षणम् इति अस्ति। पुराणशब्दस्य लक्षणम् उक्तम्। पुराणं नाम किमस्ति, सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चेदि पुराणं पञ्चलक्षणम्। पुराणस्य लक्षणमस्ति सर्गश्च प्रतिसर्गश्च वंश मन्वन्तराणि। तत्र सर्गः भवति सृजनम्, उत्पत्ति, प्रलयः, वंशकथनं, मन्वन्तराणां वंशकथनं, वंशानुजय सर्वं पञ्चलक्षणम् इति। तत्र प्रथमम् आख्यानस्य उदाहरति, यावक्रीतम् इति। यावक्रीतम् यदि किञ्चित् आख्यानस्य नाम अस्ति यवक्रीतम् इति, तत्र उदाहरणमस्ति यवक्रीतम् अधिकृत्य कृतम् आख्यानम् उपचारात् यवक्रीतम् इति लक्षणया। यवक्रीतम् इति यवक्रीतम् आधारीकृत्य किमस्ति, यवक्रीतम् यवक्रीतम् अधिकृत्य अधीते वेद इति।
तद् महाभारते वनपर्वणि तत्र किमपि अस्ति तद् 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 स्वीकृत्य कृतः ग्रन्थः अस्ति एषः आख्यातमस्ति यवक्रीतम् अधिकृत्य कृतो ग्रन्थः तर्हि आख्यानम् इत्यर्थे तत्र किमस्ति यवक्रीतम् अधीते वेद वा यवक्रीतम् अधीते वेद वा इत्यर्थे यवक्रीत शब्दात् ठक् प्रत्ययः इकादेशः आदिवृद्धि यावक्रीतिकः इति नै किमस्ति यावक्रीतिक किं रूपमस्ति यावक्रीतिकः आदिवृद्धि यावक्रीत इक यावक्रीत इक यावक्रीतिक तदनन्तरं किमस्ति अग्रिमं वासवदत्तिकः इति शब्दः आख्यायिकायाः उदाहरणम् अस्ति वासवदत्तिकः इति शब्दः तत्र किमस्ति इति तत्र किञ्चित् वैशिष्ट्यमस्ति वासवदत्ताम् अधिकृत्य कृतः ग्रन्थः इत्यर्थे अधिकृत्य कृते ग्रन्थे इति एकं सूत्रमस्ति अग्रे तदग्रे भविष्यति 1467 इदानीं वयं 1270 मध्ये वयं स्मः तत् सूत्रं भवति